ఓం అగజాననపద్మార్కం గజాననమహర్నిశం అనేకదం తం భక్తానాం ఏకదంతముపాస్మహే అఖండమండలాకారం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తస్మై శ్రీగురవే నమః. శారదం భోజవదనావదనంబుజే సర్వదాస్మాకం సన్నిధిం క్రియాత్. యం ప్రవ్రజంతం అనుపేతం అపేతకృత్యం ద్వైపాయనో విరహకాతర ఆజుహావ పుత్రేతి తన్మయతయా తరవోభినేదుః తం సర్వభూతహృదయం మునిం ఆనతోస్మి. నిగమకల్పతరోర్గళితం ఫలం శుకముఖాత్ అమృతద్రవసంయుతం పిబత భాగవతం రసం ఆలయం ముహుః. అహోహో రసికాః భువి భావుకాః. పరీక్షిదువాచ బ్రహ్మణ్యనిర్దేశ్యే నిర్గుణే గుణవృత్తయః కథం చరంతి శ్రుతయః సాక్షాత్ సదసతః పరే. శ్రీశుక ఉవాచ బుద్ధింద్రియమనః ప్రాణాన్ జనానామసృజత్ ప్రభుః మాత్రార్థం చ భవార్థం చ ఆత్మనే కల్పనాయ చ. సైషా హి ఉపనిషద్ బ్రాహ్మీ పూర్వేషాం పూర్వజైర్ధృత శ్రద్ధయా ధారయేద్యస్తాం క్షేమం గచ్చేత్ అకించనః. అత్ర తే వర్ణయిష్యామి గాథాం నారాయణాన్వితాం నారదస్య చ సంవాదమృషేర్నారాయణస్య చ. ఏకదా నారదో లోకాన్ పర్యటన్ భగవత్ప్రియః సనాతనమృషిం ద్రష్టుం యయౌ నారాయణాశ్రమం. యో వై భారతవర్షేऽస్మిన్ క్షేమాయ స్వస్థయే నృణాం ధర్మజ్ఞానసమోపేతం ఆకల్పాత్ ఆస్థితస్తపః. తత్రోపవిష్టమృషిభిః కలాపగ్రామవాసిభిః పరీతం ప్రణతో పృచ్ఛత్ ఇదమేవ కురుద్వః. తస్మై హ్యవోచత్ భగవాన్ ఋషీణాం శృణ్వతామిదం. యో బ్రహ్మవాదః పూర్వేషాం జనలోకనివాసినాం. శ్రీభగవానువాచ స్వాయంభువ బ్రహ్మసత్రం జనలోకే భవత్పురా తత్ర స్థానాం మానసానాం మునీనాం ఊర్ధ్వరేతసాం శ్వేతద్వీపం గతవతి త్వయి ద్రష్టుం తదీశ్వరం. బ్రహ్మవాదస్సు సంవృత్తః శ్రుతయో యత్ర శేరతే తత్ర అయమభూత్ ప్రశ్నః. త్వం మాం యమనుపృచ్ఛసి తుల్యశ్రుతతపశ్శీలాః తుల్యస్వీయారిమధ్యమాః అపి చక్రుః ప్రవచనం ఏకం శుశ్రూషవోపరే. సనందన ఉవాచ స్వసృష్టమిదమాపీయశయానం సహ శక్తిభిః తదుంతే బోధయన్ చక్రుః తల్లింగైః శ్రుతయః పరం. యథా శయానం సమ్రాజం వందినస్తత్పరాక్రమైః ప్రత్యూషే అభ్యేత్య సుశ్లోకైః బోధయంతి అనుజీవినః. శ్రుతయ ఊచుః జయ జయ జహి జయ జయ జహ్యజాం అజిత దోషగృభీతగుణాం త్వమసి యదాత్మనా సమవరుద్ధ సమస్తభగః. అగజగదోకసాం అఖిలశక్త్యవబోధక తే క్వచిదజయా ఆత్మనః చ చరతః అనుచరేన్ నిగమః. బృహదుపలబ్ధమేతత్ అభయంతి అవశేషతయా యత
उदयास्तमयौ विकृते मृदि वा अविकृतात् अतः ऋषयो दधुः त्वयि मनोवचनाचरितं कथम् अयथाः भवन्ति भुवि दत्तपदानि नृणाम् इति तव सूरयः त्र्यधिपते अखिललोकमलक्षपणकथामृताब्धिमवगाह्य तपांसि जहुः किमुत पुनः स्वधामविधुताशय कालगुणाः परम भजन्ति ये पदम् अजस्रसुखानुभवं धृतज इव श्वसन्ति असुभृतः यदि तेनुविधा महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविधोऽन्वयोऽत्र चरमः अन्नमयादिषु यः सदसतः परं त्वम् अथ यदेषु अवशेषं ऋतम् उदरमुपासते य ऋषिवर्त्मसु कूर्पदृशः उदरमुपासते ये ऋषिवर्त्मसु कूर्पदृशः परिसरपद्धतिं हृदयम् आरुणयोदहरं तत उदगादनन्त तव धाम शिरः परमं पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे स्वकृतविचित्रयोनिषु विशन्निव हेतुतया तरतमतः चकास्सि अनलवत् स्वकृतानुकृतिः अथ विदधाः स्वमूषु अविदधं तव धाम समं विरजधियः अन्ववयन्ति अभिविपण्यवः एकरसं स्वकृतपुरेषु अमीषु अबहिरन्तरसंवरण तव पुरुषं वदन्ति अखिलशक्तिधृतः अंशकृतम् इति नृगतिं विविच्य कवयः निगमावपनं भवत उपासतेऽङ्घ्रिम् अभवं भुवि विश्वसिताः दुरवगमात्मतत्त्वनिगमाय तव आत्ततनोः दुरवगमात्मतत्त्वनिगमाय तवात्ततनोः चरितमहामृताब्धिपरिवर्तपरिश्रमणाः न परिलषन्ति केचित् अपवर्गमपि ईश्वर ते चरणसरोजहंसकुलसङ्गविसृष्टगृहाः त्वदनुपथं कुलायमिदम् आत्मसुहृत्प्रियवच्चरति तथा उन्मुखे त्वयि हिते प्रिये आत्मनि च न बता रमन्ति अहो असदुपासनया आत्मनः यदनुशया भ्रमन्ति उरुभये कुशरीरभृतः निभृतमरुन्मनोक्षदृढयोगयुजो हृदि यन्मुनय उपासते तत् अरयोऽपि ययो स्मरणात् स्त्रियः उरगेन्द्रभोगभुजदण्डविषक्तधियः वयमपि ते समाः समदृशः अङ्घ्रिसरोजसुधाः क इह नु वेद बत अवरजन्मलयः अग्रसरं यत उदगात् ऋषिः यमनु देवगणाः उभये तर्हि न सन् न चासत् उभयं न च कालजवः किमपि नत्र शास्त्रं किमपि न तत्र शास्त्रम् अवकृष्य शयीत यदा जनिमसतः सतो मृतिम् उतात्मनि ये च भिदां विपणं ऋतं स्मरन्ति उपदिशन्ति ते आरूपितैः
त्रिगुणमयः पुमानिति भिदायत् अबोधकृताः त्वयि न ततः परत्र स भवेत् अवबोधरसे सदिव मनस्त्रिवृत्त्वयि विभाति असत् आमनुजात् सदभिमृशन्ति अशेषमिदम् आत्मतया आत्मविदः न हि विकृतिं त्यजन्ति कनकस्य तदात्मतया स्वकृतमनुप्रविष्टमिदम् आत्मतया वसितं तव पर्येचरन्ति अखिलसत्त्वनिकेततया ते उत पदा आक्रमन्ति अविगणय्य शिरो निरुतेः परिवजसे पशूनिव गिरा विबुधानपि तान् त्वयि कृतसौहृदाः खलु पुनन्ति न ये विमुखाः त्वमकर्णः स्वराट् अखिलकारकशक्तिधरः तव बलिमुद्वहन्ति समदन्ति अजय अनिमिषाः वर्षभुजः अखिलक्षितिपतेरिव विश्वसृजः विदधति यत्र ये त्वधिकृताः भवतश्चकिताः स्थिरचरजातयस्युरजयोत्थनिमित्तयुजः स्थिरचरजातयस्युः अजया उत्थनिमित्तयुजः विहर उदीक्षया यदि परस्य विमुक्त ततः न हि परमस्य कश्चिदपरो न परश्च भवेत् वियत इव अपदस्य तव शून्यतुलां दधतः अपरिमितात् भ्रुवास्तनुभृतो यदि सर्वगतः तर्हि न शास्यत इति नियमः ध्रुव नेतरथः अजनिचयन्मयं तत् अविमुच्य नियन्तृ भवेत् सममनुजानतां यदमतं मतदुष्टतया न घटत उद्भवः प्रकृतिपूरुषयोरजयोः उभययुजा भवन्ति असुभृतः जलबुद्बुदवत् त्वयि त इमे ततो विविधनामगुणैः परमे सरित इव अर्णवे मधुनि लील्युः अशेषरसाः नृषु तव मायया भ्रमममीष्ववगत्य भृशं त्वयि सुधियः अभवेदधति भावम् अनुप्रभवं कथम् अनुवर्ततां भवभयं तव यद्भ्रुकुटिसृजति मुहुः त्रिनेमिः अभवच्छरणेषु भयम् विजितहृषीकवायुभिः अदान्तमनस्तुरगं ये इह यतन्ति यन्तुम् अतिलोलम् उपायखिदः व्यसनशतन्विताः समवहाय गुरोश्चरणं वणिज इव अजा सन्ति अकृतकर्णधराः जलधौ वणिज इवाज सन्ति अकृतकर्णधरा जलधौ स्वजनसुतात्मदारधनधामधरा असुरथैः त्वयि सति किं नृणां श्रजत आत्मनि सर्वरसेः इति सदजानतां मिथुनतो रतये चरतां सुखयति कोन्मिह स्वविहतेः स्वनिरस्तभगे इति सदजानतां मिथुनतो रतये चरतां सुखयति कोन्मिह स्वविहतेः स्वनिरस्तभगे भुवि पुरुपुण्यतीर्थसदनानि ऋषयो विमदाः त उत भवत्पदाम्बुजहृदः आघभिदङ्घ्रिजलाः दधति सकृन्मनस्त्वयि ये आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथान् भुवि पुरुपुण्यतीर्थसदनानि ऋषयो विमदास्त उत भवत्पदाम्बुजहृदः
आघभैदङ्घ्रिजलः दधति सकृन्मनस्त्वयि य आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथान् सत इदमुत्थितं सदिति चेत् ननु तर्कहतं व्यभिचरति क्वच मनुषा न तथा उभययुक् व्यवहृतये विकल्प इषितः अन्धपरम्परया भ्रमयति भारती ते उरुवृत्तिभिः उक्तजडान् न यदिदमग्र आसा न भविष्यत् अतो निधनात् अनुमितमन्तरा त्वयि विभाति मृषैः करसे त्वयि विभाति मृषा एकरसे अत उपमीयते द्रविणजातिविकल्पपथैः वितथमनो विलासमृतमिति अवयन्ति अबुधाः अत उपमीयते द्रविणजातिविकल्पपथैः वितथमनो विलासं ऋतमिति अवयन्ति अबुधाः स यत् अजयातु अजामनुषयीत गुणांश्च जुषन् भजति सरूपतां तदनु मृत्युम् अपेतभगः त्वमुत जहासिताम् अहिरिवत्वचम् आत्तभगः महसि महीयसे अष्टगुणिते अपरिमेयभगः यदि न समुद्धरन्ति यतयः हृदि कामजटाः दुरधिगमः असतां हृदि गतः अस्मृतकण्ठमणिः दुरधिगमो सतां हृदि गतः अस्मृतकण्ठमणिः असुतृपयोगिनाम् उभयतोऽप्यसुखं भगवन् अनपगतान्तकात् अनधिरूढपदात् भवतः त्वदमगमी न वेत्ति भवदुत्थशुभाशुभयोः गुणविगुणान् त्वदवगमी न वेत्ति भवदुत्थशुभाशुभयोः गुणविगुणान्वयान् तर्हि देहभृतं च गिरः अनुयुगम् अन्वहं सगुण गीतपरम्परया श्रवणभृतो यतस्त्वम् अपवर्गगतिः मनुजैः द्युपतय एव ते न ययुरन्तम् अनन्ततया त्वमपि यत् अन्तरा अण्डनिचया ननु सावरणाः कैवरजांसि भान्ति वयसा सह यच्छ्रुतयः त्वयि फलन्ति अतन्निरसनेन भवन्निधनः श्रीभगवानुवाच इत्येतद् ब्रह्मणः पुत्र आश्रुत्यात्मानुशासनं सनन्दनमथानर्चुः सिद्धा ज्ञात्वा आत्मनो गतिम् इत्यशेषसमाम्नाय पुराणोपनिषद्रसः समुद्धृतः पूर्वजातैः व्योमयानैर्महात्मभिः त्वं च एतत् ब्रह्मदायाद श्रद्धया आत्मानुशासनं धारयन् चरगां कामं कामानां भर्जनं नृणां श्रीशुक उवाच एवं स ऋषिणादिष्टं गृहीत्वा श्रद्धया आत्मवान् पूर्णः श्रुतधरः राजन् आह वीरव्रतो मुनिः नारदो उवाच नमस्तस्मै भगवते कृष्णाय अमलकीर्तये यो धत्ते सर्वभूतानाम् अभवाय विशतिः कलाः इत्याद्यमर्षिमानम्य तच्छिष्यांश्च महात्मनः ततो गात् आश्रमं साक्षात् पितुर्द्वैपायनस्य मे सभाजितो भगवता कृतासनपरिग्रहः तस्मै तद्वर्णयामास नारायणमुखाच्छ्रुतम् इत्येतद्वर्णितं राजन् यन्नः प्रश्नः कृतस्त्वया यथा ब्रह्मणि अनिर्देश्ये निर्गुणेऽपि मनश्चरेत् योऽस्य उत्प्रेक्षक आदिमध्यनिधनेः यो अव्यक्तजीवेश्वरः यः सृष्ट्वेदम्
అనుప్రవిశ్య ఋషిణా చక్రే పురః శాస్తితాః యం సంపద్య జహాతి అజాం అనుషయీ సుప్తః కులాయం యథా తం కైవల్య నిరస్తయోనిం అభయం ధ్యాయేత్ అజస్రం హరిం. ఇది శ్రీమద్భాగవతే మహాపురాణే పారమహంస్యాం సంహితాయాం దశమస్కంధే నారద నారాయణ సంవాదే వేదస్తుతిర్నామ సప్తాశీతితమోऽధ్యాయः. మంగళం యాదవేంద్రాయ మహనీయ గుణాబ్ధయే నందగోపతనూజాయ సార్వభౌమాయ మంగళం. భూమన్ కాయేన వాచా ముహురపి మనసా త్వద్బల ప్రేరితాత్మా యద్యత్ కుర్వే సమస్తం తదిహ పరతరే త్వయి ఆశావర్పయామి. జాత్యాపీహ స్వపాకః త్వయి నీతమనః కర్మ వాగింద్రియార్థప్రాణः విశ్వం పునీతే నతో విముఖమనాః తత్పదాద్ విప్రవర్యః. శ్రీహరయే నమః.